वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सपिञ्जराय तुतिमते पथीनां पतये नमो नमो हरिकेशाय पवेतिने पुष्टानां पतये नमो नमो पुरुषाय नमो पुरुषाय व्याधिनेनां पतये नमो नमो भवति हेते जगतां पतये नमो नमः रुद्राय तते क्षेत्राणां पतये नमो नमः सूताय हन्ति वनानां पतये नमो नमः रोहिताय सर्वते वृक्षाणां पतये नमो नमः भुवन्तः भुवनन्ताः भुवन्तभैर्यस्तोत्रयीनां पतये नमो नमो मन्त्रिणे वाण्याक्षाणां पतये नमो नमः कुचेर्भोगाय वृन्दहेपतीनां पतये नमो नमः कृष्णाय तया धृतनां पतये नमो नमः सहमानाय व्याधिनाः व्याधिनेन पतये नमो नमः निखङ्गिणे कुभाय सेनानां पतये नमो नमो निजेरवे परिजनाय रण्याय पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निखङ्गिणे कुतिपते दशराण पतये नमो नमः श्रीगाय भ्योजिघागुं सभ्यो मुटतां पतये नमो नमः श्रीमद्भ्यो नचन्तर्वृन्दायां पतये नमो नमः नमः सपिञ्जराय नमः नमः ॐ नमः ओष्णे किणे गिरिजयाय परुञ्चानां पतये नमो नमः श्रीमद्भ्यो धन्वाय वचवो नमो नमः आतन्मानेभ्यः प्रदाने वचवो नमो वचवो नमो नमः जलो वचवो नमो नमः नमो नमः स्वभ्यो चारचवो नमो नमः नमो नमयानेभ्यः आसिने वचवो नमो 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 जलोधा वचवो नमो नमः सभाभ्यः सभापति वचवो नमो नमो स्वेभ्यो सुपति वचवो नमो नमः नमो नमः व्याधिनेभ्यो विदन्ति वचवो नमो नमः उग्णाभ्यस्त्रियति वचवो नमो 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 गणेभ्यो गणपति वचवो नमो नमः प्रातेभ्यो प्रातपति वचवो नमो नमो कृतेभ्यो कृतपति वचवो नमो नमो विरूपेभ्यो स्वरूपे वचवो नमो नमः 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 सेनाभ्यः सेनाने वचवो नमो नमो रथेभ्यो रथे वचवो नमो नमः क्षत्रियासन्दे वचवो नमो नमः सुभ्यो त्वमे वचवो नमो नमः सुदुदावे वचवो नमो नमः कुलालेभ्यः कर्माणे वचवो नमो नमः निकालेभ्यः वक्तिचे वचवो नमो नमः स्वनेभ्यो प्रिय वचवो नमो नमः सभ्यः सपति वचवो नमो नमो भवाय च रुद्राय च नमः सर्वाय च वसुपतये च नमः नीलग्रीवाय श्रीकण्ठाय च नमः कपटिने च युतकेश च नमः सहस्राक्षतन्वने च नमो गिरिशयाशिष्टाय च नमो मेदुष्टामाय च तोय च भुमते च नमस्वाय च वामनाय च नमो बृहते च वरिहिरसे च नमो वृधाय च वृधेः वृधाय च वृधेः च वृधाय च वृधेः च नमः सुन्दुर्याय च हनन्याय च नमो विष्णवेः च तज प्रणसाय च नमो निखण्डिने च बुद्धिमते नमतीक्ष्णे च धने च नमः स्वायुधाय धन्वने च नमः सुताय च प्रियाय च नमः काट्याय च निवेद्याय च नमः कुल्याय च सरस्य च नमनादेय च भेषन्ताय च नमः कूप्याय च प्रियाय च नमः वेद्याय च प्रिया नमः वीरदित्याय दित्याय च नमो वर्षाय च नमो वात्याय च धेक्ष्णाय च नमो वास्तुपाय च वास्तुय च नमः सोमाय च रुद्राय समस्ताम्राय च नमः संगवे च वसुपतये च नमः पशुपतये च नमः उग्राय च भीमाय च नमो ग्रहेवधाय दूरे वधान्ते हरेयसे च नमो वृक्षेभ्यो हरिकेशेभ्यः नमः हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च वस्कराय च नमः शिवाय च शिवतराय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणामतीर्याय च कुल्याय च नमः सत्याय च देव्याय च नमः शिलयाय नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः तीर्याय च कुल्याय च नमः सत्याय च भेन्याय च नमः शिखत्याय च प्रभजाय च नमः किंसिताक्षणाय च नमः कपटिने च कुलस्तये च नमः हिरण्याय च प्रतियाय च नमः वज्राय च घोष्ट्याय च रम्याय च लिहजाय च नमः हृदयाय च निवेष्ट्याय च नमः काट्याय च गौवरेष्ठाय च नमः सुस्याय च हरित्याय च नमः पापुं संध्यार्जस्याय च नमो लोप्याय च लोप्याय च नमः ओर्याय सूर्याय च नमः सूर्याय च नमः प्रणाय प्रणासाय च
यथाः समधिपते दुष्पते पतङ्ग्रास्मन्नरातुरम्मा जाति शिवा तनोः शिवाः विस्वभावेकधीः शिवाभिवेकधि तया नो मृडजीवसे परिणोः रुद्रस्य हेतुमृडकृते जगायोः अवस्थिरामा भवाभ्यः तानानो विष्टाते गयाद्मृडः परे मृडः नीरुष्टमस्वतमा सुमना भव परमे विच आयुधन्निधाय वृतावसा आचरं विप्राभवे व्राजये वृन्दानिलोहित नमस्ते भगवः जाते सत्रसा वुन्धेतयोग्यः असन्पन्नपन्तुताः सहस्रहस्रबाहो सहितयः तासामेषा नो भगवः पराचीना मुखाग्रधेरसंख्या सहस्रायोग्याः दीर्घपुत्रयोजने वदन्मानि तन्मसे अस्मिन् महत्यावनन्तर्वाहरे दीर्घपुत्रयोजने वदन्मानि तन्मसे दीनग्रीवाहासिति कण्ठाधिपगुणमुद्रावृताः दीर्घपुत्रयोजने वदन्मानि तन्मसे दीनग्रीवाहासिति कण्ठाः सर्वावचमाचराः दीर्घपुत्रयोजने वदन्मानि तन्मसे वदन्मानि तन्मसे वदन्मानि तन्मसे वदन्मानि तन्मसे नमः संभवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः नमो विर्मिने च कवचिने च नमो वरमिणे च वरोधिने च नमः दुन्दुभ्याय च हनन्याय च नमः ॐ महादेतीर्थानि प्रचरन्ति श्रिकाहस्तानि खङ्गिणः एकापुंसहस्रयोजने वदन्वानि तन्मसि येने कुविविधन्ति पात्रे कुर्वतो जनान एकापुंसहस्रयोजने वदन्वानि तन्मसि जयेतावन्तश्च भूपुंसतो वितस्तिरिः तेषुत्रयोजने वदन्वानि तन्मसि नमोऽस्तु तेभ्यो चेति विजयकामिकव तेभ्यो दशप्राचीदशदक्षिणादिसंविज्योति स्वाहा तेभ्यो नमोऽस्ते नो भवते नो प्रलयन्तु ते नो निधुनजते नमः नमोऽस्तु तेभ्यो जयन्तजेतावादेकवः तेभ्यो दशप्राचीदशदक्षिणादिसंविज्योति स्वाहा तेभ्यो नमो असुते नो भवते नो प्रलयन्तु ते नो निधुनजते नमः नमोऽस्तु तेभ्यो जयवृत्तव्याङ्गेकामिकवः तेभ्यो दशप्राचीदशदक्षिणादिसंविज्योति स्वाहा तेभ्यो नमोऽस्ते नो भवते नो प्रलयन्तु ते नो दादृक्मते तन्मः हरे ओम हरे ओम ओम भुवः ओम जनातपं सत्यं हरे ओम वय भुंसो प्रदेवृता प्रजाते मये कते तवाग दाम्बिके वये कते तवाग अवन्द्रमणि अजयत्रं भगवाय धानो वसदान श्रीयसदायाता भेगजपति भेगजङ्गवे स्वाभेगजम्मा मोक्षेत्रं भगं न जामहे सुगन्धिं पुष्टिवर्धनं मृभानुमवन्दनां मृत्योर्क्षीयमामृतादात्रं भगं न जामहे सुगन्धिं पतिवेदनं मृभानुमवन्दनादितो क्षीयमामतः एतदे रुद्रावत सन्देहे पुरो भरो मुजदेवतो दीहि अवत धनुर्वापिना भावतः प्रतिवाद एवं सन्नः शिवो दीहि त्रायुगं जगतने कस्य वशत्रायुगं मह जलेदयुगत्रायुगता जलत्रायुगस्तत्रायुगं मा शिवो नाम सुदृते नमते वसुमाहि वंशीहि निवर्तयाम्यायुगेनाध्याय प्रजननाय रायोगासूर्याय हरे ओम उग्रश्च भीमश्च भान्तश्च धुनिश्च सा स्वाभिजिवः स्वाहा अग्निगुं हृदये नासने गुं हृदये क्रीडपशो पतिं कृष्ण हृदयनाः सर्वा तस्मान् मसीसानामन्यो महादेवन्तः गङ्गा प्रदन्ने गणनाशो वानेशितु हसो सिंहिनिको चाभ्याम् उग्रं लोहितेन मित्रवंशो गतीना रुद्रालोकेणयं प्रविणमलोककृताः भवस्य मृत्यर्लचान्दय पाशोदयं मापृतः चदयं भर्वृसा पुरीताता हरे ओम भाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च कटुश्च मे स्वरश्च मे श्लोकश्च मे सुश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जनेन कर्मन्ता मा प्राणश्च मे पानश्च मे व्यानश्च मे शुच मे चितञ्च मे आधितञ्च मे वाक्च मे मनश्च मे श्रोतञ्च मे श्मञ्च मे
क्रीडा च मे मोदं च मे जातं च मे जनिक्यमानं च मे शक्तं च मे सुकृतं च मे जनेन भवन्तामादितं च मे मृतं च मे क्षमं च मे नभय च मे जीवातु च मे दीर्घायुं च मे नमित्रं च मे वयनं च मे शुभं च मे सेनं च मे सुभा च मे सुदिनं च मे जनेन भवन्तामाजन्ता च मे धाता च मे क्षेम च मे दिति च मे विश्वं च मे मह च मे सवितं च मे सवितं च मे वित्रं च मे ज्येष्ठं च मे सो च मे प्रसो च मे शीलं च मे जय च मे जनेन भवन्तामाह तच्च मे मय च मे प्रियं च मे नुकाम च मे काम च मे काम च मे मच मे सो मन च मे ओ सो मन च मे गम च मे गरुणं च मे श्रेय च मे जत मे जनेन भवन्तामा ओ च मे सो निता च मे पस च मे रस च मे धिता च मे समेदि च मे समेदि च मे विच च मे येदं च मे ओ विजन जनेन भवन्तामा रैश्च मे रायश्च मे पुषं च मे पुष्य मे भुज मे भुज मे कृत च मे कृत मे गोविंद च मे भवन्तामा भूतं च मे वेद च मे भूतं च मे वेग च मे सुभ च मे सुमति च मे रिद्ध च मे रिद्धि च मे कृत च मे मति च मे सुमति च मे जनेन भवन्तामा वेद च मे जवा च मे मावा च मे क्रा च मे कुला च मे गलवा च मे प्रियंका च मे नव च मे श्यामा का च मे निवारा धो धोमा च मे भवन्तामा अस्मा च मे मृगा च मे धृता च मे वृता च मे धृता च मे फल च मे हिरण्यं च मे तच मे श्यामं च मे लोहं च मे तच मे जनेन भवन्तामा च मे आवच मे आवा च मे वेद मे आवद च मे रवजा च मे रवजा च मे जावजा च मे भगवान्या च मे वितं च मे विधिं च मे भूतं च मे होरि मे भवन्तामा सुमसरी च मे गाम च मे सिद्ध मे सुमन च मे दिया च मे वेद च मे भवन्तामा अग्नि च मे इंद्र च मे सोम च मे इंद्र च मे सविता च मे इंद्र च मे है सरस्वती सरस्वती च महेन्द्र च मे भूभा च मे इंद्र च मे बृहति च मे इंद्र च मे जनेन भवन्तामा इंद्र च मे इंद्र च मे वरुण च मे इंद्र च मे धात च मे इंद्र च मे कुशा च मे इंद्र च मे वरुण च मे इंद्र च मे इंद्र च मे देवा इंद्र च मे भवन्तामा पृथ्वी च मे इंद्र च मे इंद्र च मे इंद्र च मे देव च मे इंद्र च मे समा च मे इंद्र च मे निदान च मे इंद्र च मे दित च मे इंद्र च मे भवन्तामा हुंस मे रस च मे लाभ च मे अधिपति च मे उपा हुंस च मे इंद्र च मे इंद्र वाच मे मैत्र वरुणा च मे आसना च मे सुब्रं च मे वंच मे भवन्तामा अग्रयणश्च मे वैश्वा देवा च मे ध्रुवा च मे नरवा च मे इंद्रा च मे महावैश्वदेवा महादेवा च मे ईश्वरयाग्रं च मे विष्णु च मे शिव च मे हरिवं च मे भवन्तामा सो च मे सदा च मे वायव्या च मे द्रोणहलद च मे ग्रावणा च मे धितवने च मे भूतं च मे आधवने च मे ददुदं च मे भगवतत्वा च मे भवन्तामा अवि च मे धर्म च मे कर्म च मे शूर च मे मान च मे जन च मे पृथ्वी च मे दीति च मे यं च मंगलयः भवन्तं च मे भवन्तामा घृतं च मे दं च मे वदव च मे दम्भोरा च मे घृतं च मे भवन्तामा एका च मे त्रिधा च मे षट् च मे पंच च मे सप्त च मे नव च मे गत च मे दश च मे पंच च मे पंच च मे सप्त च मे नव च मे एक च मे एकविंशति च मे त्रिंशत् च मे तद्विंशति च मे पंचविंशति च मे नवविंशति च मे शतविंशति च मे एकत्रिंशत् च मे त्रिशतं च मे भवन्तामा चतुर्दश मे षोडश मे द्वादश मे षोडश मे विंशति मे विंशति मे चतुर्विंशति मे चतुर्विंशति च मे अष्टाविंशति मे द्वादश मे द्वात्रिंशत् मे द्वात्रिंशत् च मे षट्त्रिंशत् च मे चतुर्द्वारिंशत् च मे चतुर्द्वारिंशत् च मे षट्द्वारिंशत् मे भवन्तामा षट् मे देवाय मे देवहि च मे पंचावि च मे ऋत च मे देवाय मे तजोहि च मे भवन्तामा वृषभा च मे पठोहि च मे उषा च मे नवा च मे देव च मे नवाजन च मे भवन्तामा वाजाय स्वाहा मृतवाय स्वाहा विजाय स्वाहा मृतवे स्वाहा हनुमते स्वाहा हेममुदाय स्वाहा वेनकुंसिकाय स्वाहा वेनकुंगान्याय स्वाहा अन्याय भोवनाय स्वाहा भगवते स्वाहा अधिपते स्वाहा देवते स्वाहा प्रजापते स्वाहा यन्ते रामित्राजन्ता जमन ऊर्जेत्वा विषयत्वा प्रजानाधिपत्याय आयुर्जनेन कल्पन्ता प्राणुजनेन कल्पन्ता विजुनेन कल्पन्ता श्रोत्रं जनेन कल्पन्ता वाजनेन कल्पन्ता मनोजनेन कल्पन्ता भाजनेन कल्पन्ता ब्रह्मजनेन कल्पन्ता ज्योतिजनेन कल्पन्ता सजनेन कल्पन्ता विषजनेन कल्पन्ता संयोजनेन कल्पन्ता मावृदन्तश्च स्मृतिदन्तश्च सदैव स्वाहा हरिः ओम ऋचं वाचं प्रपदे मनोजयो प्रपदे सामं प्राणं प्रपदे श्रोत्रं
प्रजन्योदयां सन्नो भवन्तु नराधियतां सन्नो इंद्राववदयं धामो तन्नो विरवदन्नो इंद्रापूर्ववासदयं सीमिदासदं जो सन्नो देवीरविष्टयो सन्नो रविश्रवन्नो चौना पृथिवीनो वानि चरानि मे सञ्जाना सर्वदा आपो हितामे हुता दातना मनजयो जोवासवादिनं देवास्मादिन्द्वा आवोजने दातना ओम द्यो शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोगलयः शान्तिवनस्पतयः शान्तिपृथिवीदेवाः शान्तिब्रह्मशान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि तामा शान्तिरेधि ॐ पुष्पाणि देव सवितर्भुरितानि पराशुरदन्तन्नासुवः ॐ महारासुवः ॐ महासद्योजातं प्रपद्यां सद्योजातं मे नमो भवे भवे न शुभमो धुवाय नमः वामदेवाय नमः ज्येष्ठाय नमः रुद्राय नमः कालाय नमः कल्पनाय नमः दुर्गुणाय नमः बलाय नमः बलप्रथमाय नमः सबुधभराय नमः नन्ना गोरेभ्यो गोरेभ्यो वरदरेभ्यो वरदरेभ्यो तत्साय महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् श्रावणं सन्निध्यां सर्वदानं ब्रह्मस्मै सोमा शिवो नामास्तुते नमस्ते वतुमामाय वंशीः निवर्तयाम्याय तेनाध्यायाय सूर्याय विश्वानि देव सवितर्भुरितानि पराहुतन्मा आसुवाजोः शान्तिरन्तरिक्षं शान्ति पृथिवी शान्तिरापः शान्तिरोगलयः शान्तिवनस्पतयः शान्तिविश्वेदेवाः शान्तिब्रह्मशान्ति सर्वगुं शान्ति शान्तिरेव शान्ति सामा शान्तिरेधिः ॐ सर्वेषां वा एषवेदान तदनुभञ्जते रसेनाभिभञ्जते ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनात् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनात् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनात् मृत्योर्मुक्षीयमामृतात् शिवाय नमः शिवतराय च नमः ॐ शिवाय नमः शिवतराय च नमः सनकादिक ब्रह्मादिक भूतादिक
जग करता जग हरता सुख करता दुख हरता जग पालन करता ओम हर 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 महादेव ब्रह्मा विष्णु सदा शिव जानते अविवेका बोले जानते अविवेका प्रणवाक्षर के माधे ओम अक्षर के माधे यह तीनों एका ओम हर हर महादेव काशी में विश्वनाथ विराजे नंदा ब्रह्मचारी बोले नंदा ब्रह्मचारी नित उठ ध्यान लगावे शिव जी के दर्शन पावे महिमा अति प्यारी ओम हर हर महादेव त्रिगुण शिव जी की आरती जो कोई नर गावे बोले प्रेम सहित गावे कहता शिवानंद स्वामी भजत हरे हरे स्वामी मनवांछित फल पावे ओम हर हर महादेव ओम कर्पूर गौरम करुणावतारम संसार सारम भुजगेन्द्रहारम सदा वसंतं हृदयारविंदे भवं भवानी सहितं नमामि दाता के दरबार में सभी खड़े हाथ जोड़ देने वाला एक है मांगे लाख करोड़ सिंह चढ़े दुर्गा मिले गरुड़ चढ़े भगवान बैल चढ़े शिव जी मिले पूर्ण हो सब काम दाता इतना दीजिए जामे कुटुंब समाय मैं भी भूखा न रहूं मेरा साधु भी भूखा न जाए कल भी तेरा आसरा आज भी तेरी याद घड़े घड़े तेरा आसरा प्रभु छैल तुम्हारा आवास दीन बंधु दुख भंजना घट घट के आधार फूलों की वर्षा करो कोटि कोटि नमस्कार मंत्र पुष्पांजलि समर्पयामि वशंकर भगवान की जय हर हर महादेव शाम सदा शिवाय नमः पापोहं पापकर्माहं त्वं त्राहि मां पार्वतीनाथ सर्व पापो हरवा गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगत्यं सुख संपत्ति पुण्योहं तव दर्शनात्